श्रीगणेशदुर्गस्तोत्रम्। श्रीकृष्ण उवाच वद शिव महानाथ पार्वती रमणेश्वर दैत्यसङ्ग्रामवेलायां स्मरणीयं किमेश्वर। ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्यान्तरं महत्। गणेशदुर्गदिव्यं च शृणु वक्ष्यामि भक्तितः। त्रिपुरवधवेलायां स्मरणीयं कमीश्वर। दिव्यदुर्गप्रसादेन त्रिपुराणां वधः कृतः। श्रीकृष्ण उवाच हेरम्बश्च दुर्गमिदं वद त्वं भक्तवत्सल। ईश्वर उवाच शृणु वत्स प्रवक्ष्यामि दुर्गं वैनायकं शुभं। सङ्ग्रामे च शमशानेश्च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात्। प्रत्यां रक्षतु हेरम्बः आग्रे यां घृतेजसा। यां यां लम्बोदरो रक्षेत् नैकृत्यां पार्वतीसुतः। प्रतीच्यां वक्रतुण्डस्य वाव्यां वरदप्रभु। गणेश्वरः पातु औदिच्याम् ईशान्यामीश्वरस्तथा। ऊर्ध्वं रक्षेत् धूम्रवर्णो हादस्तापापनाशनः। एवं दशदिशो रक्षेत् हेरम्बो विघ्ननाशनः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः कोटिजन्म कृत्पापम् एकावृत्तेन नश्यति। गणेशाङ्गारशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवशमानयेत्। मात्रागं सहस्राणि सुरापापशतानि च तत्क्षणातानि नश्यन्ति गणेशतीर्थवन्दनात्। नैवेद्यं वक्रतुण्डस्य नरो भुक्ते तु भक्तितः। राजदानसहस्राणि तेषां फलमवाप्नुयात्। कदाचित् पठ्यते भक्त्या हेरम्बस्य प्रसादतः। साङ्किनी डाङ्किनी भूत प्रेतवाताल राक्षसा ब्रह्म राक्षस कुष्माण्डा प्रणश्यन्ति च दूरतः। भुजरे वाताळपत्रे वा दुर्गं हेरम्बमालिखेत्। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावृतं भक्त्या पठे नित्यं तु यो नरः। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथिवीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। वद शिव महानाथ पार्वती रमणेश्वर दैत्यसङ्ग्रामवेलायां स्मरणीयं किमेश्वर। ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्यान्तरं महत्। गणेशदुर्गदिव्यं च शृणु वक्ष्यामि भक्तितः। त्रिपुरवधवेलायां स्मरणीयं कमीश्वर। दिव्यदुर्गप्रसादेन त्रिपुराणां वधः कृतः। श्रीकृष्ण उवाच हेरम्बश्च दुर्गमिदं वद त्वं भक्तवत्सल। ईश्वर उवाच शृणु वत्स प्रवक्ष्यामि दुर्गं वैनायकं शुभं। सङ्ग्रामे च शमशानेश्च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात्। प्रत्यां रक्षतु हेरम्बः आग्रे यां घृतेजसा। यां यां लम्बोदरो रक्षेत् नैकृत्यां पार्वतीसुतः। प्रतीच्यां वक्रतुण्डस्य वाव्यां वरदप्रभु। गणेश्वरः पातु औदिच्याम् ईशान्यामीश्वरस्तथा। ऊर्ध्वं रक्षेत् धूम्रवर्णो हादस्तापापनाशनः। एवं दशदिशो रक्षेत् हेरम्बो विघ्ननाशनः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः कोटिजन्म कृत्पापम् एकावृत्तेन नश्यति। गणेशाङ्गारशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवशमानयेत्। मात्रागं सहस्राणि सुरापापशतानि च तत्क्षणातानि नश्यन्ति गणेशतीर्थवन्दनात्। नैवेद्यं वक्रतुण्डस्य नरो भुक्ते तु भक्तितः। राजदानसहस्राणि तेषां फलमवाप्नुयात्। कदाचित् पठ्यते भक्त्या हेरम्बस्य प्रसादतः। साङ्किनी डाङ्किनी भूत प्रेतवाताल राक्षसा ब्रह्म राक्षस कुष्माण्डा प्रणश्यन्ति च दूरतः। भुजरे वाताळपत्रे वा दुर्गं हेरम्बमालिखेत्। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावृतं भक्त्या पठे नित्यं तु यो नरः। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथिवीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। वद शिव महानाथ पार्वती रमणेश्वर
दैत्यसङ्ग्रामवेलायां स्मरणीयं किमेश्वर। ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्यान्तरं महत्। गणेशदुर्गदिव्यं च शृणु वक्ष्यामि भक्तितः। त्रिपुरवधवेलायां स्मरणीयं कमीश्वर। दिव्यदुर्गप्रसादेन त्रिपुराणां वधः कृतः। श्रीकृष्ण उवाच हेरम्बश्च दुर्गमिदं वद त्वं भक्तवत्सल। ईश्वर उवाच शृणु वत्स प्रवक्ष्यामि दुर्गं वैनायकं शुभम्। सङ्ग्रामे च शमशानेश्च अरण्ये चोरसङ्कटे। नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात्। प्रत्यां रक्षतु हेरम्बः आग्रे यां घृतेजसा। यां लम्बोदरो रक्षेत् नैकृत्यां पार्वतीसुतः। प्रतीच्यां वक्रतुण्डस्य वाव्यां वरदप्रभु। गणेश्वरः पातु औदिच्याम् ईशान्यामीश्वरस्तथा। ऊर्ध्वं रक्षेत् धूम्रवर्णो हादस्तापापनाशनः। एवं 10 दिशो रक्षेत् हेरम्बो विघ्ननाशनः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः। कोटिजन्म कृत्पापम् एकावृत्तेन नश्यति। गणेशाङ्गारशेषेण दिव्यदुर्गेण मन्त्रितं। ललाटं चर्चितं येन त्रैलोक्यवशमानयेत्। मात्रागं सहस्राणि सुरापापशतानि च तत्क्षणातानि नश्यन्ति गणेशतीर्थवन्दनात्। नैवेद्यं वक्रतुण्डस्य नरो भुक्ते तु भक्तितः। राजदानसहस्राणि तेषां फलमवाप्नुयात्। कदाचित् पठ्यते भक्त्या हेरम्बस्य प्रसादतः। साङ्किनी डाङ्किनी भूत प्रेतवाताल राक्षसा। ब्रह्म राक्षस कुष्माण्डा प्रणश्यन्ति च दूरतः। भुजरे वातालपत्रे वा दुर्गं हेरम्बमालिखेत्। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावृतं भक्त्या पठे नित्यं तु यो नरः। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथिवीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। वद शिव महानाथ पार्वती रमणेश्वर। दैत्यसङ्ग्रामवेलायां स्मरणीयं किमेश्वर। ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्यान्तरं महत्। गणेशदुर्गदिव्यं च शृणु वक्ष्यामि भक्तितः। त्रिपुरवधवेलायां स्मरणीयं कमीश्वर। दिव्यदुर्गप्रसादेन त्रिपुराणां वधः कृतः। श्रीकृष्ण उवाच हेरम्बश्च दुर्गमिदं वद त्वं भक्तवत्सल। ईश्वर उवाच शृणु वत्स प्रवक्ष्यामि दुर्गं वैनायकं शुभम्। सङ्ग्रामे च शमशानेश्च अरण्ये चोरसङ्कटे। नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात्। प्रत्यां रक्षतु हेरम्बः आग्रे यां घृतेजसा। यां लम्बोदरो रक्षेत् नैकृत्यां पार्वतीसुतः। प्रतीच्यां वक्रतुण्डस्य वाव्यां वरदप्रभु। गणेश्वरः पातु औदिच्याम् ईशान्यामीश्वरस्तथा। ऊर्ध्वं रक्षेत् धूम्रवर्णो हादस्तापापनाशनः। एवं 10 दिशो रक्षेत् हेरम्बो विघ्ननाशनः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः। कोटिजन्म कृत्पापम् एकावृत्तेन नश्यति। गणेशाङ्गारशेषेण दिव्यदुर्गेण मन्त्रितं। ललाटं चर्चितं येन त्रैलोक्यवशमानयेत्। मात्रागं सहस्राणि सुरापापशतानि च तत्क्षणातानि नश्यन्ति गणेशतीर्थवन्दनात्। नैवेद्यं वक्रतुण्डस्य नरो भुक्ते तु भक्तितः। राजदानसहस्राणि तेषां फलमवाप्नुयात्। कदाचित् पठ्यते भक्त्या हेरम्बस्य प्रसादतः। साङ्किनी डाङ्किनी भूत प्रेतवाताल राक्षसा। ब्रह्म राक्षस कुष्माण्डा प्रणश्यन्ति च दूरतः। भुजरे वातालपत्रे वा दुर्गं हेरम्बमालिखेत्। करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावृतं भक्त्या पठे नित्यं तु यो नरः। कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदानसहस्राणि पृथिवीदानशतानि च गजदानसहस्रं च गणेशस्तवनात् फलम्। वद शिव महानाथ पार्वती रमणेश्वर। दैत्यसङ्ग्रामवेलायां स्मरणीयं किमेश्वर। ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्यान्तरं महत्।
गणेशदुर्गदिव्यं च शृणु वक्ष्यामि भक्तितः त्रिपुरवधवेलायां स्मरणीयं कमीश्वर दिव्यदुर्गप्रसादेन त्रिपुराणां वधः कृतः। श्रीकृष्ण उवाच हेरम्बश्च दुर्गमिदं वद त्वं भक्तवत्सल। ईश्वर उवाच शृणु वत्स प्रवक्ष्यामि दुर्गं वैनायकं शुभम् संग्रामे च शमशानेश्च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात् प्रत्यां रक्षतु हेरम्बः आग्रे यां घृतेजसा यां यां लम्बोदरो रक्षेत् नैकृत्यां पार्वतीसुतः प्रतीच्यां वक्रतुण्डस्य वाव्यां वरदप्रभु गणेश्वरः पातु औदिच्याम् ईशान्यामीश्वरस्तथा ऊर्ध्वं रक्षेत् धूम्रवर्णो हादस्तापापनाशनः एवं 10 दिशो रक्षेत् हेरम्बो विघ्ननाशनः हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः कोटिजन्म कृत्पापम् एकावृत्तेन नश्यति गणेशाङ्गारशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवशमानयेत् मात्रागं सहस्राणि सुरापापशतानि च तत्क्षणातानि नश्यन्ति गणेशतीर्थवन्दनात् नैवेद्यं वक्रतुण्डस्य नरो भुक्ते तु भक्तितः राजदान सहस्राणि तेषां फलमवाप्नुयात् कदाचित् पठ्यते भक्त्या हेरम्बस्य प्रसादतः सांकिनी डाङ्किनी भूत प्रेतवाताल राक्षसा ब्रह्म राक्षस कुष्माण्डा प्रणश्यन्ति च दूरतः भुजरे वा तालपत्रे वा दुर्गं हेरम्बमा लिखेत् करमूले धृतं येन करस्था सर्वसिद्धयः एकमावृतं भक्त्या पठे नित्यं तु यो नरः कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदान सहस्राणि पृथिवीदानशतानि च गजदान सहस्रं च गणेशस्तवनात् फलम् वद शिव महानाथ पार्वती रमणेश्वर दैत्यसङ्ग्रामवेलायां स्मरणीयं किमेश्वर। ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्यागुह्यन्तरं महत् गणेशदुर्गदिव्यं च शृणु वक्ष्यामि भक्तितः त्रिपुरवधवेलायां स्मरणीयं कमीश्वर दिव्यदुर्गप्रसादेन त्रिपुराणां वधः कृतः। श्रीकृष्ण उवाच हेरम्बश्च दुर्गमिदं वद त्वं भक्तवत्सल। ईश्वर उवाच शृणु वत्स प्रवक्ष्यामि दुर्गं वैनायकं शुभम् संग्रामे च शमशानेश्च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात् प्रत्यां रक्षतु हेरम्बः आग्रे यां घृतेजसा यां यां लम्बोदरो रक्षेत् नैकृत्यां पार्वतीसुतः प्रतीच्यां वक्रतुण्डस्य वाव्यां वरदप्रभु गणेश्वरः पातु औदिच्याम् ईशान्यामीश्वरस्तथा ऊर्ध्वं रक्षेत् धूम्रवर्णो हादस्तापापनाशनः एवं 10 दिशो रक्षेत् हेरम्बो विघ्ननाशनः हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः कोटिजन्म कृत्पापम् एकावृत्तेन नश्यति गणेशाङ्गारशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवशमानयेत् मात्रागं सहस्राणि सुरापापशतानि च तत्क्षणातानि नश्यन्ति गणेशतीर्थवन्दनात् नैवेद्यं वक्रतुण्डस्य नरो भुक्ते तु भक्तितः राजदान सहस्राणि तेषां फलमवाप्नुयात् कदाचित् पठ्यते भक्त्या हेरम्बस्य प्रसादतः सांकिनी डाङ्किनी भूत प्रेतवाताल राक्षसा ब्रह्म राक्षस कुष्माण्डा प्रणश्यन्ति च दूरतः भुजरे वा तालपत्रे वा दुर्गं हेरम्बमा लिखेत् करमूले धृतं येन करस्था सर्वसिद्धयः एकमावृतं भक्त्या पठे नित्यं तु यो नरः कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदान सहस्राणि पृथिवीदानशतानि च गजदान सहस्रं च गणेशस्तवनात् फलम् वद शिव महानाथ पार्वती रमणेश्वर दैत्यसङ्ग्रामवेलायां स्मरणीयं किमेश्वर। ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्यागुह्यन्तरं महत् गणेशदुर्गदिव्यं च शृणु वक्ष्यामि भक्तितः त्रिपुरवधवेलायां स्मरणीयं कमीश्वर दिव्यदुर्गप्रसादेन त्रिपुराणां वधः कृतः।
श्रीकृष्ण उवाच हेरम्बश्च दुर्गमिदं वद त्वं भक्तवत्सल। ईश्वर उवाच शृणु वत्स प्रवक्ष्यामि दुर्गं वैनायकं शुभम्। संग्रामे च शमशानेश्च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात्। प्रत्यां रक्षतु हेरम्बः आग्रे यां घृतेजसा यां यां लम्बोदरो रक्षेत् नैकृत्यां पार्वती सुतः। प्रतीच्यां वक्रतुण्डस्य वाव्यां वरद प्रभु गणेश्वरः पातु औदिच्याम् ईशान्यामीश्वरस्तथा। ऊर्ध्वं रक्षेत् धूम्रवर्णो हादस्तापापनाशनः एवं 10 दिशो रक्षेत् हेरम्बो विघ्ननाशनः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः कोटिजन्म कृत्पापम् एकावृत्तेन नश्यति। गणेशाङ्गारशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवशमानयेत्। मात्रागं सहस्राणि सुरापापशतानि च तत्क्षणातानि नश्यन्ति गणेशतीर्थवन्दनात्। नैवेद्यं वक्रतुण्डस्य नरो भुक्ते तु भक्तितः राजदान सहस्राणि तेषां फलमवाप्नुयात्। कदाचित् पठ्यते भक्त्या हेरम्बस्य प्रसादतः सांकिनी डाङ्किनी भूत प्रेतवाताल राक्षसा ब्रह्म राक्षस कुष्माण्डा प्रणश्यन्ति च दूरतः। भुजरे वातालपत्रे वा दुर्गं हेरम्बमा लिखेत् करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावृतं भक्त्या पठे नित्यं तु यो नरः कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदान सहस्राणि पृथिवीदान शतानि च गजदान सहस्रं च गणेशस्तवनात् फलम्। वद शिव महानाथ पार्वती रमणेश्वर दैत्यसङ्ग्राम वेलायां स्मरणीयं किमेश्वर। ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्या गुह्यन्तरं महत्। गणेशदुर्ग दिव्यं च शृणु वक्ष्यामि भक्तितः। त्रिपुरवद वेलायां स्मरणीयं कमीश्वर। दिव्यदुर्ग प्रसादेन त्रिपुराणां वधः कृतः। श्रीकृष्ण उवाच हेरम्बश्च दुर्गमिदं वद त्वं भक्तवत्सल। ईश्वर उवाच शृणु वत्स प्रवक्ष्यामि दुर्गं वैनायकं शुभम्। संग्रामे च शमशानेश्च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात्। प्रत्यां रक्षतु हेरम्बः आग्रे यां घृतेजसा यां यां लम्बोदरो रक्षेत् नैकृत्यां पार्वती सुतः। प्रतीच्यां वक्रतुण्डस्य वाव्यां वरद प्रभु गणेश्वरः पातु औदिच्याम् ईशान्यामीश्वरस्तथा। ऊर्ध्वं रक्षेत् धूम्रवर्णो हादस्तापापनाशनः एवं 10 दिशो रक्षेत् हेरम्बो विघ्ननाशनः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः कोटिजन्म कृत्पापम् एकावृत्तेन नश्यति। गणेशाङ्गारशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवशमानयेत्। मात्रागं सहस्राणि सुरापापशतानि च तत्क्षणातानि नश्यन्ति गणेशतीर्थवन्दनात्। नैवेद्यं वक्रतुण्डस्य नरो भुक्ते तु भक्तितः राजदान सहस्राणि तेषां फलमवाप्नुयात्। कदाचित् पठ्यते भक्त्या हेरम्बस्य प्रसादतः सांकिनी डाङ्किनी भूत प्रेतवाताल राक्षसा ब्रह्म राक्षस कुष्माण्डा प्रणश्यन्ति च दूरतः। भुजरे वातालपत्रे वा दुर्गं हेरम्बमा लिखेत् करमूले धृतं येन करस्था सर्वसिद्धयः। एकमावृतं भक्त्या पठे नित्यं तु यो नरः कल्पकोटिसहस्राणि शिवलोके महीयते। लिङ्गदान सहस्राणि पृथिवीदान शतानि च गजदान सहस्रं च गणेशस्तवनात् फलम्। वद शिव महानाथ पार्वती रमणेश्वर दैत्यसङ्ग्राम वेलायां स्मरणीयं किमेश्वर। ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्या गुह्यन्तरं महत्। गणेशदुर्ग दिव्यं च शृणु वक्ष्यामि भक्तितः। त्रिपुरवद वेलायां स्मरणीयं कमीश्वर। दिव्यदुर्ग प्रसादेन त्रिपुराणां वधः कृतः। श्रीकृष्ण उवाच हेरम्बश्च दुर्गमिदं वद त्वं भक्तवत्सल। ईश्वर उवाच शृणु वत्स प्रवक्ष्यामि दुर्गं वैनायकं शुभम्।
संग्रामे च शमशानेश्च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात् प्रत्यां रक्षतु हेरम्बः आग्रे यां घृतेजसा यां यां लम्बोदरो रक्षेत् नैकृत्यां पार्वतीसुतः प्रतीच्यां वक्रतुण्डस्य वाव्यां वरदप्रभु गणेश्वरः पातु औदिच्याम् ईशान्यामीश्वरस्तथा ऊर्ध्वं रक्षेत् धूम्रवर्णो हादस्तापापनाशनः एवं 10 दिशो रक्षेत् हेरम्बो विघ्ननाशनः हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः कोटिजन्म कृत्पापम् एकावृत्तेन नश्यति गणेशाङ्गारशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवशमानयेत् मात्रागं सहस्राणि सुरापापशतानि च तत्क्षणातानि नश्यन्ति गणेशतीर्थवन्दनात् नैवेद्यं वक्रतुण्डस्य नरो भुक्ते तु भक्तितः राजदानसहस्राणि तेषां फलमवाप्नुयात् कदाचित् पठ्यते भक्त्या हेरम्बस्य प्रसादतः सांकिनी डाङ्किनी भूत प्रेतवाताल राक्षसा ब्रह्म राक्षस कुष्माण्डा प्रणश्यन्ति च दूरतः भुजरे वातालपत्रे वा दुर्गं हेरम्बमालिखेत् करमूले धृतं येन करस्था सर्वसिद्धयः एकमावृतं भक्त्या पठे नित्यं तु यो नरः कल्पकोटिसहस्राणि शिवलोके महीयते लिंगदान सहस्राणि पृथ्वीदान शतानि च गजदान सहस्रं च गणेशस्तवनात् फलम् वद शिव महानाथ पार्वती रमणेश्वर दैत्य संग्राम वेलायां स्मरणीयं किमेश्वर ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्यान्तरं महत् गणेश दुर्ग दिव्यं च शृणु वक्ष्यामि भक्तितः त्रिपुरवद वेलायां स्मरणीयं कमीश्वर दिव्य दुर्ग प्रसादेन त्रिपुराणां वधः कृतः श्रीकृष्ण उवाच हेरम्बस्य दुर्गमिदं वद त्वं भक्तवत्सल ईश्वर उवाच शृणु वत्स प्रवक्ष्यामि दुर्गं वैनायकं शुभं संग्रामे च शमशानेश्च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात् प्रत्यां रक्षतु हेरम्बः आग्रे यां घृतेजसा यां यां लम्बोदरो रक्षेत् नैकृत्यां पार्वतीसुतः प्रतीच्यां वक्रतुण्डस्य वाव्यां वरदप्रभु गणेश्वरः पातु औदिच्याम् ईशान्यामीश्वरस्तथा ऊर्ध्वं रक्षेत् धूम्रवर्णो हादस्तापापनाशनः एवं 10 दिशो रक्षेत् हेरम्बो विघ्ननाशनः हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः कोटिजन्म कृत्पापम् एकावृत्तेन नश्यति गणेशाङ्गारशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवशमानयेत् मात्रागं सहस्राणि सुरापापशतानि च तत्क्षणातानि नश्यन्ति गणेशतीर्थवन्दनात् नैवेद्यं वक्रतुण्डस्य नरो भुक्ते तु भक्तितः राजदानसहस्राणि तेषां फलमवाप्नुयात् कदाचित् पठ्यते भक्त्या हेरम्बस्य प्रसादतः सांकिनी डाङ्किनी भूत प्रेतवाताल राक्षसा ब्रह्म राक्षस कुष्माण्डा प्रणश्यन्ति च दूरतः भुजरे वातालपत्रे वा दुर्गं हेरम्बमालिखेत् करमूले धृतं येन करस्था सर्वसिद्धयः एकमावृतं भक्त्या पठे नित्यं तु यो नरः कल्पकोटिसहस्राणि शिवलोके महीयते लिंगदान सहस्राणि पृथ्वीदान शतानि च गजदान सहस्रं च गणेशस्तवनात् फलम् वद शिव महानाथ पार्वती रमणेश्वर दैत्य संग्राम वेलायां स्मरणीयं किमेश्वर ईश्वर उवाच शृणु कृष्ण प्रवक्ष्यामि गुह्यान्तरं महत् गणेश दुर्ग दिव्यं च शृणु वक्ष्यामि भक्तितः त्रिपुरवद वेलायां स्मरणीयं कमीश्वर दिव्य दुर्ग प्रसादेन त्रिपुराणां वधः कृतः श्रीकृष्ण उवाच हेरम्बस्य दुर्गमिदं वद त्वं भक्तवत्सल ईश्वर उवाच शृणु वत्स प्रवक्ष्यामि दुर्गं वैनायकं शुभं संग्रामे च शमशानेश्च अरण्ये चोरसङ्कटे नृपद्वारे ज्वरे घोरे येनैव मुच्यते भयात्
प्रत्यां रक्षतु हेरम्बः आग्रे यां घृतेजसा यां यां लम्बोदरो रक्षेत् नैकृत्यां पार्वतीसुतः प्रतीच्यां वक्रतुण्डस्य वाव्यां वरदप्रभु गणेश्वरः पातु औदिच्याम् ईशान्यामीश्वरस्तथा ऊर्ध्वं रक्षेत् धूम्रवर्णो हादस्तापापनाशनः एवं 10 दिशो रक्षेत् हेरम्बो विघ्ननाशनः हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः कोटिजन्म कृत्पापम् एकावृत्तेन नश्यति गणेशाङ्गारशेषेण दिव्यदुर्गेण मन्त्रितं ललाटं चर्चितं येन त्रैलोक्यवशमानयेत् मात्रागं सहस्राणि सुरापापशतानि च तश्चलातानि नश्यन्ति गणेशतीर्थवन्दनात् नैवेद्यं वक्रतुण्डस्य नरो भुक्ते तु भक्तितः राजदान सहस्राणि तेषां फलमवाप्नुयात् कदाचित् पठ्यते भक्त्या हेरम्बस्य प्रसादतः सांकिनी डाङ्किनी भूत प्रेतवाताल राक्षसा ब्रह्म राक्षस कुष्माण्डा प्रणश्यन्ति च दूरतः भुजरे वातालपत्रे वा दुर्गं हेरम्बमा लिखेत् करमूले धृतं येन करस्था सर्वसिद्धयः एकमावृतं भक्त्या पठे नित्यं तु यो नरः कल्पकोटिसहस्राणि शिवलोके महीयते लिङ्गदान सहस्राणि पृथिवीदानशतानि च गजदान सहस्रं च गणेशस्तवनात् फलम् इति श्री पद्मपुराणे गणेशदिव्यदुर्गस्तोत्रम् श्रीगणेशार्पणमस्तु। ॐ गङ्गणपतये नमः।